स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। दशमकक्षायाः शेमुषी पाठ्यपुस्तके विचित्रसाक्षी इति पाठं पठन्तः स्मः। एषः पाठः विचित्रसाक्षी अयं पाठः ओम प्रकाश ठक्कुर विरचितकथायाः सम्पादितः अंशः अस्ति। इयं कथा बङ्गसाहित्यकार बङ्किमचन्द्र चटर्जी द्वारा न्यायाधीशरूपेण प्रदत्तनिर्णयोपरि आधारिता अस्ति। न्यायकर्तारः सत्यासत्य निर्णयार्थं यदा कदा तादृशीनां युक्तीनां प्रयोगं कुर्वन्ति याभिः प्रमाणं विनापि न्यायः स्यात्। अस्यां कथायामपि न्यायाधीशेन तथैव मार्गः आचरितः इति इदानीं कथायाः आरम्भः। कश्चन निर्धनो जनः भूरि परिश्रम्य किञ्चित् वित्तम् उपार्जितवान्। तेन वित्तेन स्वपुत्रम् एकस्मिन् महाविद्यालये प्रवेशं दापयितुं सफलो जातः। तत्तनयः तत्रैव छात्रावासे निवसन् अध्ययने संलग्नः समभूत्। एकदा स पिता तनुजस्य रुग्णतामाकर्ण्य व्याकुलो जातः पुत्रं द्रष्टुं च प्रस्थितः। परम् अर्थकार्ष्येन पीडितः सः बस् यानं विहाय पदातिरेव प्राचलत्. So we have learnt this paragraph in the previous class that there was a poor man. With his hard work he has earned little money. With the help of that money he could get admission of his son in a reputed college, and he made his son to study in the hostel. One day he received the news that his son is not well. He is sick. So immediately he started towards his son. Then because he did not have money, so instead of going by bus, he started by foot. By foot only he started to go there. So let us see the grammar points first. Kaschana. कश्चन कः अधिकं चन कश्चन विसर्गसन्धिः भवति। निर्धनो जनः निर्धनः जनः निर्धनो जनः विसर्गसन्धिः। भूरि वेरी इम्पार्टेंट, भूरि विल कम इन अव्ययास आल्सो। भूरि नाम अधिकं बहु भूरि भोजनम् इति वदामः। परिश्रम्य परि अधिकं श्रम अधिकं ल्यप् प्रत्ययः अस्ति। किंचित किम अधिकं चित किंचित भवति। वित्तं वित्तं नाम धनम्। उपार्जितवान् नाम संपादितवान्। उप अधिकं अर्ज अधिकं तवतु प्रत्ययः। तेन वित्तेन तेन धनेन स्वपुत्रं स्वस्य पुत्रं स्वपुत्रं एकस्मिन् महाविद्यालये, पश्यन्तु महाविद्यालये इत्यस्य विशेषणम् एकस्मिन्, प्रवेशं दापयितुं सफलो जातः सफलः जातः सफलो जातः विसर्गसन्धिः। तत्तनयः तत्तधिकं तनयः तत्तनयः तनयः नाम पुत्रः, वेरी इम्पार्टेंट। तनयः आत्मजः सूनुः सुतः पुत्रः इति पर्यायपदानि। आत्मजस्तनयः सूनुः सुतः पुत्रः इति भवति। तत्रैव सन्धिं जानन्ति एव, तत्र अधिकम् एव तत्रैव वृद्धिसन्धिः। छात्रावासे अत्र समासः अस्ति। छात्राणाम् आवासे छात्रावासे। पुनरेकवारं लिखन्तु। छात्रावासे छात्राणाम् आवासे छात्रावासे इति भवति। निवसन् वेरी इम्पार्टेंट, नि अधिकं वस् अधिकं शत्रु प्रत्ययः। पठन् पठन्तौ पठन्तः इतिवत् निवसन्। अध्ययने संलग्नः समभूत्। एकदा स पिता तनूजस्य नास्ति तनुजस्य, उ स्मॉल, यू शुड मेक स्मॉल उ। तनुजः तनुजः तनयः, अवगतम्? तनुजः रुग्णताम् आकर्ण्य, रुग्णः व्याधि,
व्याधिग्रस्तः इत्यर्थः. Akarna, Rugna will come many times in the letter writing. Many of you feel difficult to understand this. Rugnaha, Vyadigrastaha, patient. He was unwell. Akarnya, Adikam, Karnadikam, Lepratyah. Vyakulo Jataha, Vyakulaha Jataha, Vyakulo Jataha, Vyakulaha. दुःखी व्याकुलः नाम दुःखी अभवत्. पुत्रं द्रष्टुं दृश्यादिकं तुमं च प्रस्थितः. प्रस्थितः मीन्स स्टार्टेड द जर्नी. प्रकर्षेण स्थितः प्रस्थितः. परम अर्थकार्ष्येन, परम अर्थकार्ष्येन संयोगः. अर्थकार्ष्येन अत्र समासः. अर्थस्य कार्ष्येन, कार्ष्यं नाम लेस्, कृशता इत्यर्थः. अर्थं धनम्, अर्थं वित्तं धनम् इति. अर्थकार्ष्येन, बिकास् ऑफ he had very less amount. पीडितः सः बस् यानं विहाय, विहाय will come in avyas, you should be very careful. विहाय living, विहाय. पदातिरेव, पदातिः अधिकम् एव, पदातिरेव विसर्गसन्धिः. पदातिः नाम यः पादाभ्यां चलति सः पदातिः, by foot. प्राचलत्. So shall we see next paragraph. पदातिक्रमणे संचलन सायं समये अप्यसौ गन्तव्यात् दूरे आसीत्. निशान्धकारे प्रसृते विजने प्रदेशे पदयात्रा न शुभावः. एवं विचार्य सः पार्श्वस्थिते ग्रामे रात्रिनिवासं कर्तुं किञ्चित् गृहस्थम् उपागतः. करुणापरो गृही तस्मै आश्रयं प्रायच्छत्. पदातिक्रमणे संचलन्, मूविंग ऑन फुट. सायं समये, when it has become the evening, अप्यसौ, this man, गन्तव्यात् दूरे एव आसीत्, he was very away from his destination. Gantavyam means destination. He was still very much away from the destination, far away from the destination. Nishandhakare, in the dark night. Prasrute, it is spreading everywhere. Vijane, where people are not there. Vijane Pradeshe, the area is people are not there. Padayatra na shubhavaha. It is not good to walk in the dark night where the people are not at all visible. Evam vicharya, thinking like that, sa parshvasthite, nearby, he reached the nearby village. Ratri nivasam kartum, he wanted to take rest in the night. Kinchit gruhastam upagataha, he went near to a house and requested them. Karunaparo gruhi. So gruhe asti iti gruhi. That the owner of that house, he was very kind enough. Tasmai ashrayam prayachat. He gave shelter to him. He told, no problem, you can sleep tonight here. Understood? Then we will see the grammar points once again. Padatikramane sanchalan. Sam adikam chal adikam shatru pratyah. Sanchalan. Samayepyasau. Samaye apyasau. Api adikam asau apyasau yan sandhi. Atra purvarupa sandhi. Gantavyam. Gam adikam tavyat. Gantavyam. दूरे आसीत्. दूरे इत्यस्य विलोमपदं समीपे, अथवा अनुच्छेदात् एव चित्वा लिखता दूरे पार्श्वे इति लेखनीयं. दूरे पार्श्वे अथवा समीपे. निशा, निशा नाम रात्रिः. निशा रात्रिः, रजनी. एवं अन्धकारः तमः. प्रसृते विजने, यत्र विजनाः न सन्ति, जनाः न भवन्ति. पदयात्रा, पदयोः यात्रा, पदयात्रा. न शुभावः, शुभम् आवहति इति शुभावः. एवं विचार्य पार्श्वस्थिते, अत्र समासः अस्ति. पार्श्वे स्थिते
पार्श्वस्थिते ग्रामे रात्रिनिवासं रात्रौ निवासं रात्रिनिवासं लिखन्तु श्रद्धया समासं रात्रौ निवासं रात्रिनिवासं कर्तुं कृ अधिकं तुमुन् कर्तुं कंचित कम अधिकम चित कंचित गृहस्थः note down it 5 stars very important गृहस्थः गृहे तिष्ठति इति गृहस्थः गृहे तिष्ठति इति गृहस्थः is it clear गृहे तिष्ठति इति गृहस्थः अवगतम् एवमेव विमानस्थः विमाने तिष्ठति इति विमानस्थः समीपस्थः वेरी ब्यूटिफुल श्लोका इज देयर दूरस्थोपि समीपस्थः यो यस्य हृदये स्थितः हृदयादत निष्क्रान्तः समीपस्थोपि दूरगः दूरस्थः दूरे तिष्ठति इति दूरस्थः समीपस्थः समीपे तिष्ठति इति समीपस्थः दूरस्थोपि समीपस्थः if somebody is staying away even then he is staying near to us because yo yasya hridaye sthitah one who stays in your heart even though he is away he is very near to you once you are out of the heart samipasthopi duragaha even though you sit very near to the person you will be very far away and share such a beautiful gruhasthaha it will come वनस्थः वने तिष्ठति इति वनस्थः गृहे तिष्ठति इति गृहस्थः उपागतः समीपं गतः करुणापरः करुणान्वितः इत्यर्थः गृही गृह अधिकम् इन् प्रत्ययः दण्ड अधिकम् इन् दण्डी धन अधिकम् इन् धनी एवमेव गृह अधिकम् इन् गृही तस्मै आश्रयं प्रायच्छत् तस्मै आश्रयं दत्तवान् पुनरेकवारम् अद्य सम्पूर्णं पाठं पठामः अनन्तरं श्वः अग्रिमपाठं जानीमः कश्चन निर्धनो जनः भूरि परिश्रम्य किञ्चित् वित्तम् उपार्जितवान् तेन वित्तेन स्वपुत्रम् एकस्मिन् महाविद्यालये प्रवेशं दापयितुं सफलो जातः तत्तनयः तत्रैव छात्रावासे निवसन् अध्ययने संलग्नः समभूत् एकदा स पिता तनुजस्य रुग्णताम् आकर्ण्य व्याकुलो जातः पुत्रं द्रष्टुं च प्रस्थितः परम् अर्थकार्ष्येन पीडितः स बस्यानं विहाय पदातिरेव प्राचलत् पदातिक्रमणे सञ्चलन् सायं समये अप्यसौ गन्तव्यात् दूरे आसीत् निशान्धकारे प्रसृते विजने प्रदेशे पदयात्रा न शुभावः एवं विचार्य स पार्श्वस्थिते ग्रामे रात्रिनिवासं कर्तुं कञ्चित् गृहस्थम् उपागतः करुणापरो गृही तस्मै आश्रयं प्रायच्छत् अग्रिमपाठम् अग्रिमकक्षायां पठिष्यामः भवतु शुभदिनं भवतु अनुदिनं धन्यवादाः।